श्रीगुरुभ्यो नमः। हरिः ओम्। पीवो नागोरगिवृधस्वमेधाः श्वेतस्य शक्तिनिगितामभिश्रीः ते वायवे समनसोऽभितस्थुः विश्वे नरस्वपद्यानि चक्रुः रायेण यञ्जज्ञतो रोदसी उभे राये देवी धिषनाथादिदेवम् अथा वायुर्नियुतः षष्ठत स्वाहा उत श्वेतं वसुधिर्निरेगे आवायो प्रयाभिः प्रवायुमच्छा बृहती मनीषा बृहद्रयिं विश्ववारागोरथप्रा द्युदद्यामानियुतः पद्यमानः कविः कविमियक्षसि प्रयज्यो आनो नियुद्भिः शतिनीभिरध्वरम् सहस्रिणीभिरुपयाहि यज्ञम् वायो अस्मिन् हविषिमादयस्व यूयम् पादस्वस्तिभिः सदा नः प्रजापतेन त्वदेतान्यन्यः विश्वा जातानि परिदा बभूव यत्कामास्ते जुहमस्तन्नो हस्तो वयज्ञस्यामपदयो रहीनाम् पदीयजदम् बृहन्तम् अस्मिन् भरे नृतमम् वाजसासु प्रजापतिम् रथमजामृतस्य यजामदेवमधिनो ब्रवीतो प्रजापते त्वन्निधिपाः पुराणः देवानाम् पिता च निता प्रजानाम् पतिर्श्वस्य जगतः परस्वाहा हविर्नो देव विहवे जुषस्व तवे मे लोका प्रदिशो दिशश्च परावतो निवद उद्वतश्च प्रजापते विश्वसिर्जीवधन्य इदन्नो देव प्रतिहर्य हव्यम् प्रजापतिम् प्रथमै यज्ञियानाम् देवानामग्रे यजतै यजध्वम् स नो ददातु द्रविणगुम् सुवीर्यम् रायस्पोषम् विश्यतु नाभिमस्मे यो राय ईशे सददाय मुख्यः यः पशूनागो रक्षिताविष्ठितानाम् प्रजापतिः प्रथमजारदस्य ओ